स्वापयोदीत
प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः यो मातृमूर्तिः परमः परश्च त्रिगुणञ्जुषाणः सकलं विधत्ते त्रिस्त्रिस्त्रिधात्मा त्रिधा त्रिधा वा विदधे समस्तं त्रिधातृरूपं सकलं धराय नमः। त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आत्मदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालमास्त्वं ब्रह्म भूर्भुवस्वरूपाम् गणपतये नमस्वाहाचोदयाहुति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः
अस्यामेव प्रतिष्ठति पूर्णाहुति मुहूर्तस्तु मुहूर्तोऽस्तु ॐ विद्महे कृष्णरग्रष्टाय धीमहि